सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अहो परिशुद्धिः पूर्वं बडौदा संस्थाने शिन्दे नामकः जनपदाधिकारी आसीत्। पदोन्नतिं प्राप्नुवन् सः गच्छता कालेन जनपदस्य न्यायाधीशः अपि अभवत्। तस्य परिशुद्धः व्यवहारः नितरां ख्यातः आसीत्। राजा सयाजीरावः विदेशयात्रासमये स्वस्य आप्तसहायकत्वेन शिन्देवर्यम् अपि नयति स्म। कदाचित् राजा फ्रान्स् देशं गतवान्। तदवसरे प्रवृत्ता घटना एषा। राजा प्यारिस् नगरे वसन् एकं सुविख्यातं सुवर्णापणं गत्वा बहूनि आभरणानि क्रीतवान्। तदनन्तरदिने तस्य आपणिकस्य प्रतिनिधिः कश्चन सिन्देवर्यम् उपसर्प्य अपृच्छत्, आर्य, भवदीयम् उपायनं वस्तुरूपेण दद्याम् उत धनरूपेण इति। किम् उपायनं, मह्यां किमर्थं धीयेत्तत् इति आश्चर्येण अपृच्छत् शिन्देवर्यः। सः आपणिकप्रतिनिधिः अवगतवान् यत् मया कीदृशेन जनेन सह व्यवहारः क्रियमाणः अस्ति इति। सः विनयेन विवृतवान्, महोदय, यः ग्राहकम् आनयेत् तस्मै उपायनदानम् अस्माकम् आपणस्य सम्प्रदायः। ह्यः भवता महाराजः एव आनीतः। तदर्थम् अस्माभिः उपायनत्वेन किञ्चित् अर्प्यते। तत् कृपया स्वीकरणीयम्। अहं तु राजसेवकः, अतः किमपि उपायनं स्वीकर्तुं नार्हामि। शिन्देवर्यः अवदत्, भवता उपायनं स्वीक्रियेत चेत् तिरस्क्रियेत् चेद्वा महाराजस्य न लाभः न वा हानिः। उपायनभागः तु आनेत्रे पार्धक्येन दीयते अस्माभिः। तथा दानस्य न आवश्यकता। यावत् उपायनत्वेन दीयते तावत् धनं मूल्ये एव न्यूनीक्रियताम्, स्पष्टतया अवदत् शिन्देवर्यः। अस्तु नाम इति उक्त्वा सः आपणप्रतिनिधिः क्षणं विचिन्त्य अवदत्, भवतः एषः परिशुद्धः व्यवहारः अस्माकं महते सन्तोषाय। एतं व्यवहारं वयं महाराजं यदि वदेम तर्हि भवतः आपत्तिः कापि न स्यात् ननु। मास्तु कथनम्। परिशुद्धः व्यवहारः मानवमात्रस्य धर्मः। सः अनुष्ठितः मया। सः प्रचारविषयः प्रशंसाविषयः वा न। अन्यच्च यदि भवन्तः एतां घटनां महाराजं वदेयुः तर्हि महाराजः पूर्वतनाधिकारिणां व्यवहारस्य विषये सन्देहम् अनादरं वा प्रकाशयेत्। एतत् मम सम्मतं न। अतः एतद्विषये क्वापि न वक्तव्यम्। शिन्देवर्यः अवदत्, अहो परिशुद्धिः नाम महतः धनस्य स्वीकारे अनिच्छा, तस्य प्रकाशने अनास्था च प्रायः भारते एव द्रष्टुं शक्या इति स्वगतं वदन् ततः निर्गतवान् सः आपणप्रतिनिधिः।